गोपीनाथनामधेयस्य यज्ञेश्वरन्नामधेयस्य वेङ्कटेश्वरन्नामधेयस्य रामचन्द्रन् शर्मणः गणेश शर्मणः पद्मनाभन् शर्मणः रामनारायण शर्मणः गोविन्दस्वामी कृष्णस्वामी शर्मणः डी विजयशंकर नामधेयस्य नवीन पी नामधेयस्य सौरी राजा शर्मणः सरोजा रामस्वामी नाम्न्याः पी एस सुन्दरं शर्मणः वेङ्कटरमणमूर्ति शर्मणः जी विक्रम नामधेयस्य विद्या नामधेयाः सबरीश मणिकण्ठन शर्मणः जी वैद्यनाथन शर्मणः यस राजलक्ष्मी नाम्न्याः राजगोपालन शर्मणः यस रंगनाथन शर्मणः प्रभानाम्न्याः महेन्द्रन नामधेयस्य विजयलक्ष्मी नाम्न्याः पी श्रीविद्या नाम्न्याः